नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं रत्नावली नाटिकायाः प्रश्नोत्तरस्य तृतीय भागस्य विषये आलोचनां करिष्यामः। तर्हि अयान्तु विषयारम्भं कुर्मः। कौशाम्बी देशः इदानीं कस्मिन् राज्ये अस्ति? इलाहाबाद उत्तर प्रदेश राज्ये। कौशाम्बी नगरीं कः निर्मितवान्? कुशस्य पुत्रः। यथा उच्यते यो गंगा पहते हस्तिनापुरे कौशाम्ब्यां निवत्स्यतीति व्याकरण महाभाष्ये। योगंधरायणः कः? उदयनस्य मंत्री। प्रवहन इत्यस्यार्थः कः? लघुनौका अथवा पोतः। सिंहलेश्वरस्य दुहिता कथम? सिंहलदेशात् आगतवती नौकया। समुद्रे नौका किम अभवत्? भग्नम अभवत्। कौशाम्बी देशस्य वणिजः तस्माद् वाणिज्यं समाप्य आगतवन्तः सिंहलदेशात्। रत्नमालायाः चिह्नं दृष्ट्वा के प्रत्यभिज्ञातवन्तः रत्नावली आगता इति। कौशाम्बी वणिजः। बाभ्रव्यः कः? कंचुकी। सिंहलेश्वरस्य अमात्यः कः? वशुभूतिः। कोसलोच्छित्तितये कः जगाम? रुम्णवान्। रुम्णवता सह कः मिलितवान्? बाभ्रव्यः। कष्टोऽयं खलु भृत्यभावः। कस्य इदं वचनं भवति? बाभ्रव्यस्य। स्वेच्छाचारी कः भवति? बाभ्रव्यः। स्वेच्छाचारी भीतः एवास्मि भर्तुः। कस्य इयम् उक्तिः? बाभ्रव्यस्य। चर्चरी इत्यस्यार्थः कः? हस्तताल शब्दाः वाद्य विशेषाः गीतभेदाः करताडनम् अनेकेषां शब्दानां मिश्रणं हर्षः क्रीडा इत्यादि नानार्थवाचका चर्चरी भवति। मदन महोत्सवासं पुरजन प्रमोदमवलोकयितुं प्रसादाभिमुखं प्रस्थितः। देव इतीदं वचनं कस्य भवति? योगंधरायणस्य। मदन महोत्सवं द्रष्टुं कः प्रसादाभिमुखं प्रस्थितवान्? राजा उदयनः। वत्सेश्वरः कः? उदयनः। वसंतकः कः? उदयनस्य विदूषकः। विस्कंभकः कः? अथवा विस्कंभकस्य लक्षणं किम्? उच्यते वृत्तवर्तिष्यमाणानां कथांसानां निदर्शकः संक्षिप्तार्थस्तु विस्कंभ आदावंकस्य दर्शिनः।
उदयनाः कीदृशः नायकाः धीरललितनायकाः किमर्थमित्युक्ते निश्चिन्ताः मृदुलाः कलाप्रियकारणात् रत्नावलीनाटिकायाः नायकाः उदयनाः धीरललितनायकाः भवति। निश्चिन्तो मृदुरनीशं कलापतो धीरललितः स्यात्। विदूषकस्य किं लक्षणं स्वस्य कार्यं वेशभूषा तथा भाषादिद्वारा यः स्वामिनं प्रसादयति स एव विदूषकः भवति। पिष्टातकोधैः इत्यत्र पिष्टात इत्यस्यार्थः कः? सुगन्धितचूर्णं किंकिरातैः इत्यस्यार्थः कः? अशोकवृक्षाणां शब्दाः। शातकुंभाः इत्युक्ते किं? सुवर्णाः। धारायन्त्रम् इत्यस्यार्थः कः? शृङ्गकाः। सैन्दुरीक्रियते अस्य व्युत्पत्तिः का? सिन्दूरस्य भावः इति सैन्दूरः। असैन्दूरं सिन्दूरीक्रियते इति सैन्दुरीक्रियते। सिन्दूर प्लस चुई प्रत्यये अभूत तदभावे चुई इत्यनेन सूत्रेण सैन्दूरीक्रियते इति भवति। उदयनस्य राजधान्याः नाम किम् आसीत्? कौशाम्बीनगरी। सित्काराः इत्यस्यार्थः कः? शृङ्गकस्य शब्दाः। नार्यः संभोगावस्थायां यं शब्दं कुर्वन्ति तमेव शब्दं सित्काराः इति वदन्ति। भुजंगलोकाः अत्र अलङ्कारः कः? कथम्? अत्र श्लेषालङ्कारः उच्यते। सर्पपक्षे भुजाभ्यां गम्यते इति भुजंगः सर्पः। तस्य लोकाः पाताललोकाः इति एकपक्षः। अपरपक्षे बीटपक्षे भ्रूलताभ्यां गम्यते इति भुजंगाः बीटपुरुषाः। तस्य लोकाः बीटसमूहाः। द्विपदिखण्डम् इत्यस्यार्थः कः? इदमेव एकप्रकारकं विशिष्टगीतं भवति। तालद्वारा गीतम् एव उद्गीयते। अत्र चत्वारः चरणाः भवन्ति। प्रत्येकं चरणे त्रयोदशाक्षराणि भवन्ति। सर्वमाहत्य चतुर्षु पादेषु 52 अक्षराणि भवन्ति चेत् तदेव द्विखण्डम् उच्यते। मदनिका का? वासवदत्तायाः सखी। चूतलतिका का? वासवदत्तायाः सखी। वासवदत्तायाः चेट्यौ के आस्ताम्। मदनिका चूतलतिके द्विपदिखण्डम् गायन्त्यौ के प्रविष्टवत्यौ। मदनिका चूतलतिके। कामदेवस्य प्रियाः दूताः कः? दक्षिणापवनाः। अद्य एतावत् पर्यन्तं तृतीय भागस्य विषये
वयम् आलोचनां कृतवन्तः श्वः चतुर्थभागस्य विषये आलोचनां करिष्यामः अतः सर्वेभ्यः धन्यवादाः नमो नमः।